प्रधानमंत्री नरेंद्र मोदी तमिलनाडु यात्रायां श्रीरामलला इत्यस्य प्राणप्रतिष्ठानुष्ठानात् प्राक् अद्य प्रमुख मन्दिरेषु विधीयते पूजार्चनम्। कम्ब रामायणस्य छन्दसामपि करिष्यति श्रवणं प्रधानमंत्री। श्रीरामलला इत्यस्य प्राणप्रतिष्ठायै अनुष्ठानस्य अद्य पंचमं दिनं। प्रातः अद्य शर्कराधिवास फलाधिवासानुष्ठानद्वयं विधास्यते। ततः अद्य एव सायंकाले पुष्पाधिवासः अपि अनुष्ठास्यते। वाराणस्याः ज्ञानवापी परिसरे अद्य प्रातः 9:00 आरभ्यते बद्धक्षेत्रस्य स्वच्छता। जनपद प्रशासनस्य अवलोकने उभाभ्यां पक्षाभ्यां प्रतिनिधयः अपि उपस्थिताः भविष्यन्ति। झारखण्डस्य मुख्यमंत्री हेमंत सोरेनः अद्य मुख्यमंत्री आवासे प्रवर्तन निर्देशालयस्य प्रश्नानाम् उत्तराणि दास्यति। धनशोधन सम्बद्ध प्रकरणमालक्ष्य पृष्ठापृष्टिः। विदेश मंत्री एस जयशंकरः समूह निरपेक्ष सम्मेलने भारतं विश्वमित्रत्वेन ख्यापितवान्। गाजा संघर्षे प्रकटितवान् चिन्ताम्। उक्तं यत् आतंकवादः न कथमपि स्वीकरिष्यते। इंडिया ओपन बैडमिंटन टूर्नामेंट इति प्रतियोगितायाः उपान्त्यचक्रे सात्विक साईराज रंकीरेड्डी चिराग शेट्टी इति जगतः द्वितीयस्थानभाक् युगलं शुक्रवासरे स्थानं सुनिश्चितवत्। युगलस्य सामोख्यमद्य मलेशिया युगलेन समं भविष्यति। अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीटी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी तमिलनाडु यात्रायाम् अस्ति। प्रधानमंत्री अद्य प्रातः 11:00 तमिलनाडु राज्यस्य तिरुचिरापल्ली स्थिते श्रीरंगनाथस्वामी मन्दिरे एकस्मिन् कार्यक्रमे भागग्रहणं करिष्यति। प्रधानमंत्री एतस्मिन् मन्दिरे विद्वद्भिः कम्ब रामायणस्य छन्दगानमपि श्रोष्यति। ततश्च प्रधानमंत्री मध्याह्ने रामेश्वरं यास्यति। तत्र श्री अरुलमिगु रामनाथस्वामी मन्दिरे दर्शनं पूजार्चनं च करिष्यति। एतस्मिन् मन्दिरे अपि प्रधानमंत्री रामायण पारायण कार्यक्रमे भागग्रहणं करिष्यति। एतस्मिन् कार्यक्रमे 8 पारंपरिकमण्डलीभिः संस्कृत अवधी कश्मीरी गुरुमुखी असमिया बांग्ला मैथिली गुजराती प्रभृति भाषासु रामकथायाः तत्रापि श्रीरामस्य अयोध्या प्रत्यागमन प्रसंगस्य वर्णनं करिष्यते। श्री अरुलमिगु रामनाथस्वामी मन्दिरे प्रधानमंत्री भजन संध्यायामपि सम्मिलितः भविष्यति। प्रधानमंत्री जनवरी मासस्य 21 दिनाङ्के धनुष्कोडी इत्यस्य कोठण्डाराम स्वामी मन्दिरे दर्शनं करिष्यति। सः धनुष्कोडीं निकषा अरिचलमुनाई इत्यत्र अपि गमिष्यति। कथ्यते यत् अत्रैव रामसेतोः निर्माणमपि अभवत्। चेन्नईनगरे सम्प्राप्तस्य प्रधानमन्त्रिणः नरेंद्र मोदिनः भव्यं स्वागतं समाचरितं। प्रधानमन्त्रिणः मोदिनः अभिनन्दनार्थं मार्गेषु महान् जनसागरः दृष्टिङ्गतः। अत्रान्तरे चेन्नईवासिनः मोदी मोदी इति जयघोषं समाचरितवन्तः। अथ प्रधानमन्त्रिणः याने पुष्पवृष्टिं कृतवन्तः। प्रधानमन्त्रिणा अपि जनाभिवादनं स्वीकृतवान्। प्रेम प्रदानार्थं च जनान् प्रति आभारम् अपि प्रकटितवान् प्रधानमन्त्री। प्रधानमंत्री नरेंद्र मोदी चेन्नई नगरे खेलो इंडिया यूथ गेम्स क्रीडानां शुभारम्भम् अपि कृतवान्। द्वाभ्यां क्रीडकाभ्यां मञ्चे प्रधानमन्त्रिणे नरेंद्र मोदिने क्रीडानाम् अग्निशलाकां समर्पितवन्तौ। प्रधानमंत्री अग्निशलाकां स्थापयित्वा शुभारम्भं कृतवान्। एतत् प्रथमवारं भवति यत् क्रीडाः दक्षिणभारते आयोज्यते। स्पर्धाः जनवरी मासस्य 31 दिनाङ्कं यावत् तमिलनाडु राज्यस्य चेन्नई मेदुरै त्रिची कोयम्बटूर इत्येतेषु 4 नगरेषु भवन्ति। प्रधानमंत्री स्वीय संबोधने उक्तवान् यत् प्रशासनं क्रीडाक्षेत्रे वर्धनं भवेत्। एतद्दिशि अनारतं प्रयासाः विधीयन्ते। प्रधानमन्त्रिणा उक्तं यत् प्रशासनस्य प्रयासानां सकारात्मकप्रभावः अधुना दृश्यते।
आज खेलो इंडिया अभियान के माध्यम से देश के हजारों एथलीट्स को हर महीने 50,000 रुपए से ज्यादा की मदद दी जा रही है। 2014 में हमने टॉप्स यानी TOPS यानी टारगेट ओलंपिक पोडियम स्कीम को लॉन्च किया था। इसके जरिए हमने टॉप एथलीट्स की ट्रेनिंग, इंटरनेशनल एक्सपोजर और बड़े स्पोर्ट्स इवेंट्स में उनका पार्टिसिपेशन सुनिश्चित किया। अब हमारी नजर इस साल पेरिस और 2028 के लॉस एंजलिस ओलंपिक गेम्स पर है। इसके लिए भी टॉप के तहत खिलाड़ियों को हर संभव मदद की जा रही है। प्रधानमंत्री उक्तवान् यत् खेल संबद्ध क्षेत्रेषु प्रशासनेन महत्वपूर्णपदक्षेपाः उत्थापिताः। प्रधानमन्त्रिणा उक्तं यत् 29-द्विसहस्रतमाब्दे यूनाम् ओलम्पिक क्रीडाः 37-द्विसहस्रतमे वर्षे ओलम्पिक क्रीडानाम् आतिथ्यदिशि कार्यं विधीयन्ते। एक अनुमान है कि आने वाले कुछ सालों में ही भारत की स्पोर्ट्स इंडस्ट्री करीब 1 लाख करोड़ रुपए की हो जाएगी। इसका सीधा लाभ हमारे युवा साथियों को होगा। बीते वर्षों में स्पोर्ट्स को लेकर जो ये जागरूकता देश में आई है, इसे ब्रॉडकास्टिंग, स्पोर्ट्स गुड्स, स्पोर्ट्स टूरिज्म और स्पोर्ट्स अपैरल जैसे बिजनेस में तेजी से वृद्धि हो रही है। हमारा प्रयास है कि स्पोर्ट्स इक्विपमेंट मैन्युफैक्चरिंग में भी भारत आत्मनिर्भर बने। आज हम 300 प्रकार के स्पोर्ट्स इक्विपमेंट मैन्युफैक्चर कर रहे हैं। खेलो इंडिया यूथ गेम्स इति क्रीडायाः शुभारंभ समारोहं युवकार्यक्रम खेलमन्त्री अनुराग सिंह ठाकुरः अपि सम्बोधितवान्। सः सविश्वासम् उक्तवान् यत् एतेषां खेलानाम् आयोजनेन युवप्रतिभा नवासरं प्राप्यते। Now we are unveiling a magnificent stage for the 6th edition of Khelo India Youth Games. These games are about pushing boundaries and embracing the spirit of youthum. From today to 31st January 2024, 5,630 young athletes from across the country will compete in 26 competitive sports, will battle it out for the glory, fueled by the athletic zeal and the unwavering spirit of sportsmanship. The thrill of squash making its debut in the Khelo India Youth Games, and in this edition, the ancient glory of Silambam showcased as a demo sport. We are building a nation where every child has the chance to experience the joy of sports. अयोध्या नगरे आयोक्ष्यमाणस्य श्रीराम विग्रहस्य प्राणप्रतिष्ठामालक्ष्य अद्य प्रातः शर्कराधिवास फलाधिवासानुष्ठानद्वयं विधास्यति। ततः अनन्तरे अद्य एव सायङ्काले पुष्पाधिवासः अपि अनुष्ठास्यते। अन्यम् अधिवाससमानमेव एतस्मिन्नपि अधिवासे भगवतः श्रीरामस्य बालस्वरूपस्य रामलला इत्येतस्य मूर्तिः पृथक् पृथक् सामग्रीषु स्थापयिष्यते। यथा शर्कराधिवासे मूर्तिः शर्करायां स्थापयिष्यते, फलाधिवासे च फलेषु अथ पुष्पाधिवासे मूर्तिः पुष्पेषु स्थापयिष्यते। अधिवासनां समाप्तेः अनन्तरं तावत् जनवरी मासस्य 22 दिनाङ्के मध्याह्ने 20 कालांशोत्तर 12 प्राणप्रतिष्ठा विधास्यते। समेषां शास्त्रीयपरम्पराणां पालनपुरस्सरं प्राणप्रतिष्ठायाः कार्यक्रमः अभिजित मुहूर्ते सम्पादयिष्यते। अयोध्या नगरे सम्प्राप्तः उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः उक्तवान् यत् प्राणप्रतिष्ठा समारोहमुद्दिश्य सकले अपि देशे महान् उत्साहः सम्प्रसृतः अस्ति। कार्यक्रमपराः सज्जताः यथासमयं पूरयेयुः, तदर्थं सततं समीक्षा समाचर्यमाणा अस्ति। वाराणस्याः ज्ञानवापी परिसरे अद्य स्वच्छता करिष्यते। अत्रान्तरे पक्षद्वयस्य अपि प्रतिनिधिद्वयं तत्र उपस्थास्यति।
सुदृढ़ सुरक्षा पुरस्सरम् आचरिष्यमाणे स्वच्छतावधौ कस्याः अपि समुदायस्य धार्मिकभावना नैव पीडिता भवेत् तदर्थं तत्र विशेषावधानता प्रदास्यते। ज्ञानवापी परिसरे स्वच्छतां सन्धार्य जनपदप्रशासनेन गुरुवासरे हिन्दू मुस्लिं पक्षयोः समूहेन समं मन्त्रणां समाचरितम्। ध्येयं यत् शीर्षन्यायालयेन जनवरी मासस्य 16 दिनाङ्के ज्ञानवापी परिसरस्य स्वच्छतायै आदिष्टः आसीत्। भूमिवञ्चना प्रकरणे प्रवर्तननिदेशालयस्य एकं दलम् अद्य झारखण्डस्य मुख्यमन्त्रिणा हेमन्त सोरेन इत्यनेन समं परिपृच्छां करिष्यति। अत्रान्तरे प्रवर्तननिदेशालयस्य अधिकारिणः रांची स्थितस्य मुख्यमन्त्रिणः आवासमुपेत्य हेमन्त सोरेन इत्यमुना भूमिवञ्चना सम्बद्धान् प्रश्नान् करिष्यन्ति। ध्येयं यत् प्रवर्तननिदेशालयः हेमन्त सोरेन इत्यमुना समं परिपृच्छार्थं साम्प्रतं यावत् 8 परिपृच्छापरं सन्देशपत्रं प्रेषितवान्। परं प्रथमं तावत् मुख्यमन्त्री प्रवर्तननिदेशालयस्य अधिकारिभिः समं परिपृच्छार्थं सहमतिं प्रकटितवान्। अत्रान्तरे प्रवर्तननिदेशालयेन राज्य आरक्षि मुख्यालयं प्रति पत्रं विलिख्य सुदृढ़ सुरक्षा व्यवस्थायै उक्तमस्ति। उपराष्ट्रपतिः जगदीप धनखडः अद्य छत्तीसगढ़स्य राजधान्यां रायपुरस्य यात्रां करिष्यति। स्वीय एकदिवसीय यात्रावधौ उपराष्ट्रपतिः छत्तीसगढ़स्य विधानसभा सदस्यान् सम्बोधयिष्यति। यात्रावधौ उपराष्ट्रपतिः रायपुरे इंदिरागांधी कृषि विश्वविद्यालयस्य 38तमे स्थापनादिवससमारोहे मुख्यातिथिरूपेण उपस्थास्यति। युगाण्डा देशस्य राजधान्यां कम्पाला इत्यत्र 19 समूहनिरपेक्षान्दोलनेन शिखरसम्मेलनं समारब्धम्। एतस्मिन् शिखरसम्मेलने विदेशमन्त्री एस जयशंकरः भारतं विश्वस्य मित्रत्वेन उक्तवान्। सममेव एस जयशंकरः उक्तवान् यत् वर्तमानसमये प्रवर्तमानः गाजास्थले संघर्षः महच्चिन्ताकरः अस्ति। एतस्य मानवीयसङ्कटस्य एकं स्थायि समाधानम् आवश्यकमस्ति। अतः सर्वैः अपि अन्ताराष्ट्रियविधिगताः नियमाः अवश्यम् अनुपालनीयाः। अवधेयं यत् एस जयशंकरः गतदिनात् समारब्धे द्विदिवसीय समूहनिरपेक्षान्दोलन शिखरसम्मेलनेन भारतीयप्रतिनिधिमण्डलस्य नेतृत्वं कृतवान्। सात्विक साईराज रंकी रेड्डी चिराग शेट्टीति जगतः द्वितीयस्थानभाग युगलं शुक्रवासरे इंडिया ओपन बैडमिंटन टूर्नामेंट इति प्रतियोगितायाः उपान्त्यचक्रे स्थानं सुनिश्चितवत्। एतस्य युगलस्य सामुख्यम् अद्य आरोनिचिया सोइवुक यिक इति नामधेयेन मलेशिया युगलेन समं भविष्यति। इतः पूर्वं शुक्रवासरे क्रीडितायाः इंडिया ओपन बैडमिंटन टूर्नामेंट इति प्रतियोगितायाः प्रागुपान्त्यचक्रे भारतीययुगलेन डेन्मार्क दलं विरुध्य प्रचण्डजयः प्राप्तः आसीत्। इतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।